श्रीलक्ष्मीनारायणकवचं श्रीगणेशाय नमः। श्रीभैरव उवाच अधुना देवी वक्ष्यामि लक्ष्मीनारायणस्य ते कवचं मन्त्रगर्भं च वज्रपञ्जरकाख्यया। श्रीवज्रपञ्जरं नाम कवचं परमाद्भुतं रहस्यं सर्वदेवानां साधकानां विशेषतः यं धृत्वा भगवान् देवः प्रसीदति परः पुमान् यस्य धारणमात्रेण ब्रह्मा लोकपितामहः ईश्वरोऽहं शिवो भीमो वासवोऽपि दिवस्पतिः सूर्यस्तेजो निधिर्देवी चन्द्रमस्तारकेश्वरः वायुश्च बलवान् लोके वरुणो यादसां पतिः कुबेरोऽपि धनाध्यक्षो धर्मराजो यमः स्मृतः यं धृत्वा सहसा विष्णुः संहरिष्यति दानवान् जघान रावणादिश्च किं वक्ष्येऽहमतः परं कवचस्यास्य सुभगे कथितोऽयं मुनिः शिवः त्रिष्टुप्छन्दो देवता च लक्ष्मीनारायणो मतः रमाबीजं पराशक्तिस्तारं कीलकमीश्वरी भोगापवर्गसिद्ध्यर्थं विनियोग इति स्मृतः। ॐ अस्य श्रीलक्ष्मीनारायणकवचस्य शिवऋषिः त्रिष्टुप्छन्दः श्रीलक्ष्मीनारायणदेवता श्रीं बीजं ह्रीं शक्तिः ॐ कीलकं भोगापवर्गसिद्ध्यर्थे पाठे विनियोगः। अथ ध्यानम्। पूर्णेन्दुवदनं पीतवसनं कमलासनं लक्ष्म्याश्रितं चतुर्बाहुं लक्ष्मीनारायणं भजे। अथ कवचम्। ॐ वासुदेवोऽवतु मे मस्तकं सशिरोरुहं ह्रीं ललाटं सदा पातु लक्ष्मी विष्णुः समन्ततः हसौः नेत्रेवता लक्ष्मी गोविन्दो जगतां पतिः ह्रीं नासां सर्वदा पातु लक्ष्मी दामोदरः प्रभुः श्रीं मुखं सततं पातु देवो लक्ष्मी त्रिविक्रमः लक्ष्मीकण्ठं सदा पातु देवो लक्ष्मीजनार्दनः नारायणाय बाहू मे पातु लक्ष्मीगदाग्रजः नमः पार्श्वौ सदा पातु लक्ष्मीनन्दैकनन्दनः अं आं इं ईं पातु वक्षो ॐ लक्ष्मी त्रिपुरेश्वरः ॐ ॐ ह्रीं ह्रीं पातु कुक्षिं हीं लक्ष्मी गरुडध्वजः ह्रीं ह्रीं ऐं ऐं पातु पृष्ठं हंसौः लक्ष्मी नृसिंहकः ॐ औं अं अः पातु नाभिं ह्रीं लक्ष्मी विष्टरस्रवः कं खं गं घं गुदं पातु श्रीं लक्ष्मी कैटभान्तकः चं छं झं झं पातु शिश्नं लक्ष्मी लक्ष्मीश्वरः प्रभुः टं ठं डं ढं कटिं पातु नारायणाय नायकः तं थं दं धं पातु चोरु नमो लक्ष्मी जगत्पतिः पं फं बं भं पातु जानू ॐ ह्रीं लक्ष्मी चतुर्भुजः यं रं लं वं पातु जङ्घे हसौः लक्ष्मी गदाधरः शं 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 हं पातु गुल्फौ ह्रीं श्रीं लक्ष्मी रथाङ्गभृत् लं छ पादौ सदा पातु मूलं लक्ष्मी सहस्रपात् गं ञं णं नं मं मे पातु लक्ष्मी सह सकलं वपुः इन्द्रो मां पूर्वतः पातु वह्निर्वह्नौ सदावतु यमो मां दक्षिणे पातु नैऋत्यां निरृतिश्च मां वरुणः पश्चिमे व्यान्मां वायव्येवतु मां मरुत् उत्तरे धनदः पायादैशान्यामी सरोवतु वज्रशक्तिदण्डखड्गपाशयष्टिध्वजाङ्किताः शशूलाः सर्वदा पान्तु दिगीसाः परमार्थदाः अनन्तः पात्वधो नित्यमूर्ध्वे ब्रह्मावताच्च मां दशदिक्षु सदा पातु लक्ष्मीनारायणप्रभुः प्रभाते पातु मां विष्णुर्मध्याह्ने वासुदेवकः दामोदरो वतात् सत्यं निषादौ नरसिंहकः संकर्षणो अर्धरात्रे व्यात्रभाते व्यात्रिविक्रमः अनिरुद्धः सर्वकालं विश्वक्सेनश्च सर्वतः रणे राजकुले द्यूते विवाते शत्रुसङ्कटे ॐ ह्रीं हसौः ह्रीं श्रीं मूलं लक्ष्मीनारायणोऽवतु ॐ ॐ ॐ रणराजचौररिपुतः पायाच्च मां केशवः ह्रीं ह्रीं हा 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 हसौः हस हसौः वह्नेर्वतान्माधवः ह्रीं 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 जलपर्वताग्निभयतः पायादनन्तो विभुः श्रीं श्रीं शशसाललं प्रतिदिनं लक्ष्मीधवः पातु मां
इतीदं कवचं दिव्यं वज्रपञ्जरकाभिधं लक्ष्मीनारायणश्रेष्ठं चतुर्वर्गफलप्रदं सर्वसौभाग्यनिलयं सर्वसारस्वतप्रदं लक्ष्मीसंवननं तत्त्वं परमार्थरसायनं मन्त्रगर्भं जगत्सारं रहस्यं त्रिदिवौकसां दशावारं पठेद्रात्रौ रतान्ते वैष्णवोत्तमः स्वप्ने वरप्रदं पश्येल्लक्ष्मीनारायणं सुधीः त्रिसन्ध्यं यः पठेन्नित्यं कवचं मन्मुखोदितं स याति परमं धाम वैष्णवं वैष्णवेश्वरः महाचीनपदस्थोऽपि यः पठेदात्मचिन्तकः आनन्दपरितस्तूर्णं लभेद्मोक्षं स साधकः गन्धाष्टकेन विलिखेद्द्रवौ भूर्जे जपन्मनुं पीतसूत्रेण संवेष्ट्य सौवर्णेनाथ वेष्टयेत् धारयेद्गुटिकां मूर्ध्नि लक्ष्मीनारायणं स्मरन् रणे रिपुन् विजित्यासु कल्याणी गृहमाविशेत् वन्ध्या वा काकवन्ध्या वा मृतवत्सा च याङ्गना सा बध्नीयान् कण्ठदेशे लभेत् पुत्रांश्चिरायुषः गुरुपदे सतो धृत्वा गुरुं ध्यात्वा मनुं जपन् वर्णलक्षपुरश्चर्याफलमाप्नोति साधकः बहुनोक्तेन किं देवी कवचस्यास्य पार्वती विनानेन न सिद्धिः स्यान्मन्त्रस्यास्य महेश्वरी सर्वागमरहस्याढ्यं तत्त्वात् तत्त्वं परात्परम् अभक्ताय न दातव्यं कुचैलाय दुरात्मने दीक्षिताय कुलीनाय स्वशिष्याय महात्मने महाचीनपदस्थाय दातव्यं कवचोत्तमं गुह्यं गोप्यं महादेवी लक्ष्मीनारायणप्रियं वज्रपञ्जरकं वर्म गोपनीयं स्वयोनिवत् वज्रपञ्जरकं वर्म गोपनीयं स्वयोनिवत् श्रीरुद्रयामले तन्त्रे श्रीदेवी रहस्ये लक्ष्मीनारायणकवचं सम्पूर्णम् विष्णुरक्षास्तोत्रम् अथवा केशवाद्यैस्तु रक्षां कुर्यात् प्रयत्नतः केशवः पातु पादौ मे जङ्घे नारायणोऽवतु माधवो मे कटिं पातु गोविन्दो गुह्यमेव च नाभिं विष्णुश्च मे पातु जठरं मधुसूदनः ऊरु त्रिविक्रमः पातु हृदयं पातु मे नरः श्रीधरः पातु कण्ठं च हृषीकेशो मुखं मम पद्मनाभस्तनौ पातु शीर्षं दामोदरोऽवतु एवं विन्यस्य चाङ्गेषु जपकाले तु साधकः निर्भयो जायते भूतवेतालग्रहराक्षसात् पुनर्नशेत् प्रयत्नेन ध्यानं कुर्वन् समाहितः पुरस्तात् केशवः पातु चक्री जाम्बूनदप्रदः पश्चान्नारायणः शङ्खी नीलजीमूतसन्निभः ऊर्ध्वमिन्दीवरश्यामो माधवस्तु गदाधरः गोविन्दो दक्षिणे पार्श्वे धन्वी चन्द्रप्रभो महान् उत्तरे हलदृग्विष्णुः पद्मकिञ्जल्कमसन्निभः आग्नेयामरविन्दाक्षो मुसली मधुसूदनः त्रिविक्रमः खड्गपाणिर्नैऋत्यां ज्वलनप्रभः वायव्यां माधवो वज्री तरुणादित्यसन्निभः ऐशान्यां पुण्डरीकाक्षः श्रीधरः पट्टिसायुधः विद्युत्प्रभो ऋषिकेश ऊर्ध्वे पातु समुद्गरः अधश्च पद्मनाभो मे सहस्रांशुशमप्रभः सर्वायुधः सर्वशक्तिः सर्वाद्यः सर्वतोमुखः इन्द्रगोपप्रभापायात् पाशहस्तो पराजितः स बाह्याभ्यन्तरे देहमव्याद्दामोदरो हरिः एवं सर्वत्र निश्चिद्रं नाम द्वादशपञ्जरं प्रविष्टोऽहं न मे किञ्चित् भयमस्ति कदाचन एवं रक्षां विधायाथ दुर्धर्षो जायते नरः सर्वेषु नृहरे मन्त्रवर्गेष्वेवं विधिर्मतः सर्वेषु नृहरेर्मन्त्रवर्गेष्वेवं विधिर्मतः सनत्कुमार प्रोक्तं विष्णुरक्षास्तोत्रं सम्पूर्णम् अम्बरीषकृतं विष्णुस्तोत्रम् अम्बरीष उवाच प्रसीद लोकनाथेश मम नाथ जनार्दन कृष्ण विष्णु जगन्नाथ सर्वलोकनमस्कृत त्वमादिस्त्वमनादिस्त्वमनन्तः पुरुषः प्रभुः अप्रमेयो विभुर्विष्णुर्गोविन्दः कमलेक्षणः महेश्वराङ्गजो मध्ये पुष्करः खगमः खगः
कव्यवाहः कपाली त्वं हव्यवाहः प्रभञ्जनः आदिदेवः क्रियानन्दः परमात्मात्मनि स्थितः त्वां प्रपन्नोऽस्मि गोविन्द जय देवकीनन्दन जय देव जगन्नाथ पाहि मां पुष्करेक्षण नान्या गतिस्त्वदन्या मे त्वमेव शरणं मम नान्या गतिस्त्वदन्या मे त्वमेव शरणं मम। श्रीलिङ्गमहापुराणे अम्बरीषकृतं विष्णुस्तोत्रं सम्पूर्णम्। श्रीगणेशाय नमः। श्रीभैरव उवाच अधुना देवी वक्ष्यामि लक्ष्मीनारायणस्य ते कवचं मन्त्रगर्भं च वज्रपञ्जरकाख्यया श्रीवज्रपञ्जरं नाम कवचं परमाद्भुतं रहस्यं सर्वदेवानां साधकानां विशेषतः यं धृत्वा भगवान् देवः प्रसीदति परः पुमान् यस्य धारणमात्रेण ब्रह्मा लोकपितामहः ईश्वरोऽहं शिवो भीमो वासवोऽपि दिवस्पतिः सूर्यस्तेजो निधिर्देवी चन्द्रमस्तारकेश्वरः वायुश्च बलवान् लोके वरुणो यादसाम्पतिः कुबेरोऽपि धनाध्यक्षो धर्मराजो यमः स्मृतः यं धृत्वा सहसा विष्णुः संहरिष्यति दानवान् जघान रावणादिश्च किं वक्ष्येऽहमतः परं कवचस्यास्य सुभगे कथितोऽयं मुनिः शिवः त्रिष्टुप्छन्दो देवता च लक्ष्मीनारायणो मतः रमाबीजं पराशक्तिस्तारं कीलकमीश्वरी भोगापवर्गसिद्ध्यर्थं विनियोग इति स्मृतः। ॐ अस्य श्रीलक्ष्मीनारायणकवचस्य शिवऋषिः त्रिष्टुप्छन्दः श्रीलक्ष्मीनारायणदेवता श्रीं बीजं ह्रीं शक्तिः ॐ कीलकं भोगापवर्गसिद्ध्यर्थे पाठे विनियोगः। अथ ध्यानम्। पूर्णेन्दुवदनं पीतवसनं कमलासनं लक्ष्म्याश्रितं चतुर्बाहुं लक्ष्मीनारायणं भजे। अथ कवचम्। ॐ वासुदेवोऽवतु मे मस्तकं सशिरोरुहं ह्रीं ललाटं सदा पातु लक्ष्मी विष्णुः समन्ततः हसौः नेत्रे वता लक्ष्मी गोविन्दो जगतां पतिः ह्रीं नासां सर्वदा पातु लक्ष्मी दामोदरः प्रभुः श्रीं मुखं सततं पातु देवो लक्ष्मी त्रिविक्रमः लक्ष्मीकण्ठं सदा पातु देवो लक्ष्मीजनार्दनः नारायणाय बाहू मे पातु लक्ष्मी गदाग्रजः नमः पार्श्वौ सदा पातु लक्ष्मीनन्दैकनन्दनः अं आं इं ईं पातु वक्षो ॐ लक्ष्मी त्रिपुरेश्वरः ॐ ॐ ह्रीं ह्रीं पातु कुक्षिं हीं लक्ष्मी गरुडध्वजः ह्रीं ह्रीं ऐं ऐं पातु पृष्ठं हंसौः लक्ष्मी नृसिंहकः ॐ औं अं अः पातु नाभिं ह्रीं लक्ष्मी विष्टरस्रवः कं खं गं घं गुदं पातु श्रीं लक्ष्मी कैटभान्तकः चं छं झं झं पातु शिश्नं लक्ष्मी लक्ष्मीश्वरः प्रभुः टं ठं डं ढं कटिं पातु नारायणाय नायकः तं थं दं धं पातु चोरु नमो लक्ष्मी जगत्पतिः पं फं बं भं पातु जानू ॐ ह्रीं लक्ष्मी चतुर्भुजः यं रं लं वं पातु जङ्घे हसौः लक्ष्मी गदाधरः शं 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 हं पातु गुल्फौ ह्रीं श्रीं लक्ष्मी रथाङ्गभृत् लं छ पादौ सदा पातु मूलं लक्ष्मी सहस्रपात् गं ञं णं नं मं मे पातु लक्ष्मी सह सकलं वपुः इन्द्रो मां पूर्वतः पातु वह्निर्वह्नौ सदावतु यमो मां दक्षिणे पातु नैऋत्यां निरृतिश्च मां वरुणः पश्चिमे व्यान्मां वायव्येवतु मां मरुत् उत्तरे धनदः पायादैशान्यामी सरोवतु वज्रशक्तिदण्डखड्गपाशयष्टिध्वजाङ्किताः शशूलाः सर्वदा पान्तु दिगीषाः परमार्थदाः अनन्तः पात्वधो नित्यमूर्ध्वे ब्रह्मावताच्च मां दशदिक्षु सदा पातु लक्ष्मीनारायणप्रभुः प्रभाते पातु मां विष्णुर्मध्याह्ने वासुदेवकः दामोदरो वतात् सत्यं निषादौ नरसिंहकः संकर्षणो अर्धरात्रे व्यात्रभाते व्यात्रिविक्रमः अनिरुद्धः सर्वकालं विश्वक्सेनश्च सर्वतः
रणे राजकुले द्यूते विवाते शत्रुसङ्कटे। ॐ ह्रीं हसौः ह्रीं श्रीं मूलं लक्ष्मीनारायणोऽवतु। ॐ ॐ ॐ रणराजचौररिपुतः पायाच्च मां केशवः। ह्रीं ह्रीं हा हा हसौः हस हसौः वह्नेर्वतान्माधवः। ह्रीं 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 जलपर्वताग्निभयतः पायादनन्तो विभुः। श्रीं श्रीं शशसाललं प्रतिदिनं लक्ष्मीधवः पातु माम्। इतीदं कवचं दिव्यं वज्रपञ्जरकाभिधं लक्ष्मीनारायणश्रेष्ठं चतुर्वर्गफलप्रदं सर्वसौभाग्यनिलयं सर्वसारस्वतप्रदं लक्ष्मीसंवननं तत्त्वं परमार्थरसायनं मन्त्रगर्भं जगत्सारं रहस्यं त्रिदिवौकसां दशावारं पठेद्रात्रौ रतान्ते वैष्णवोत्तमः। स्वप्ने वरप्रदं पश्येल्लक्ष्मीनारायणं सुधीः त्रिसन्ध्यं यः पठेन्नित्यं कवचं मन्मुखोदितं स याति परमं धाम वैष्णवं वैष्णवेश्वरः। महाचीनपदस्थोऽपि यः पठेदात्मचिन्तकः आनन्दपरितस्तूर्णं लभेद्मोक्षं स साधकः। गन्धाष्टकेन विलिखेद्द्रवौ भूर्जे जपन्मनुं पीतसूत्रेण संवेष्ट्य सौवर्णेनाथ वेष्टयेत् धारयेद्गुटिकां मूर्ध्नि लक्ष्मीनारायणं स्मरन् रणे रिपुन् विजित्यासु कल्याणी गृहमाविशेत्। वन्ध्या वा काकवन्ध्या वा मृतवत्सा च याङ्गना सा बध्नीयान् कण्ठदेशे लभेत् पुत्रांश्चिरायुषः। गुरुपदे सतो धृत्वा गुरुं ध्यात्वा मनुं जपन् वर्णलक्षपुरश्चर्याफलमाप्नोति साधकः। बहुनोक्तेन किं देवी कवचस्यास्य पार्वती विनानेन न सिद्धिः स्यान्मन्त्रस्यास्य महेश्वरी। सर्वागमरहस्याढ्यं तत्त्वात् तत्त्वं परात् परम् अभक्ताय न दातव्यं कुचैलाय दुरात्मने दीक्षिताय कुलीनाय स्वशिष्याय महात्मने महाचीनपदस्थाय दातव्यं कवचोत्तमं गुह्यं गोप्यं महादेवी लक्ष्मीनारायणप्रियं वज्रपञ्जरकं वर्म गोपनीयं स्वयोनिवत् वज्रपञ्जरकं वर्म गोपनीयं स्वयोनिवत्। श्रीरुद्रयामले तन्त्रे श्रीदेवी रहस्ये लक्ष्मीनारायणकवचं सम्पूर्णम्। विष्णुरक्षास्तोत्रम् अथवा केशवाद्यैस्तु रक्षां कुर्यात् प्रयत्नतः। केशवः पातु पादौ मे जङ्घे नारायणोऽवतु। माधवो मे कटिं पातु गोविन्दो गुह्यमेव च। नाभिं विष्णुश्च मे पातु जठरं मधुसूदनः। ऊरु त्रिविक्रमः पातु हृदयं पातु मे नरः। श्रीधरः पातु कण्ठं च हृषीकेशो मुखं मम। पद्मनाभस्तनौ पातु शीर्षं दामोदरोऽवतु। एवं विन्यस्य चाङ्गेषु जपकाले तु साधकः निर्भयो जायते भूतवेतालग्रहराक्षसात्। पुनर्नशेत् प्रयत्नेन ध्यानं कुर्वन् समाहितः। पुरस्तात् केशवः पातु चक्री जाम्बूनदप्रदः। पश्चान्नारायणः सङ्खी नीलजीमूतसन्निभः। ऊर्ध्वमिन्दीवरश्यामो माधवस्तु गदाधरः। गोविन्दो दक्षिणे पार्श्वे धन्वी चन्द्रप्रभो महान्। उत्तरे हलदृग्विष्णुः पद्मकिञ्जल्कमसन्निभः। आग्नेयामरविन्दाक्षो मुसली मधुसूदनः। त्रिविक्रमः खड्गपाणिर्नैऋत्यां ज्वलनप्रभः। वायव्यां माधवो वज्री तरुणादित्यसन्निभः। ऐशान्यां पुण्डरीकाक्षः श्रीधरः पट्टिसायुधः। विद्युत्प्रभो हृषीकेश ऊर्ध्वे पातु समुद्गरः। अधश्च पद्मनाभो मे सहस्रांशुशमप्रभः। सर्वायुधः सर्वशक्तिः सर्वाद्यः सर्वतोमुखः। इन्द्रगोपप्रभापायात् पाशहस्तो पराजितः। सबाह्याभ्यन्तरे देहमव्याद्दामोदरो हरिः। एवं सर्वत्र निश्चिद्रं नाम द्वादशपञ्जरम्। प्रविष्टोऽहं न मे किञ्चित् भयमस्ति कदाचन। एवं रक्षां विधायाथ दुर्धर्षो जायते नरः। सर्वेषु नृहरे मन्त्रवर्गेष्वेवं विधिर्मतः। सर्वेषु नृहरेर्मन्त्रवर्गेष्वेवं विधिर्मतः। सनत्कुमार प्रोक्तं विष्णुरक्षास्तोत्रं सम्पूर्णम्।
अम्बरीषकृतं विष्णुस्तोत्रम् अम्बरीष उवाच प्रसीद लोकनाथेश मम नाथ जनार्दन कृष्ण विष्णु जगन्नाथ सर्वलोकनमस्कृत त्वमादिस्त्वमनादिस्त्वमनन्तः पुरुषः प्रभुः अप्रमेयो विभुर्विष्णुर्गोविन्दः कमलेक्षणः महेश्वराङ्गजो मध्ये पुष्करः खगमः खगः कव्यवाहः कपाली त्वं हव्यवाहः प्रभञ्जनः आदिदेवः क्रियानन्दः परमात्मात्मनि स्थितः त्वां प्रपन्नोऽस्मि गोविन्द जय देवकीनन्दन जय देव जगन्नाथ पाहि मां पुष्करेक्षण नान्या गतिस्त्वदन्या मे त्वमेव शरणं मम नान्या गतिस्त्वदन्या मे त्वमेव शरणं मम। श्रीलिङ्गमहापुराणे अम्बरीषकृतं विष्णुस्तोत्रं सम्पूर्णम्। श्रीगणेशाय नमः। श्रीभैरव उवाच अधुना देवी वक्ष्यामि लक्ष्मीनारायणस्य ते कवचं मन्त्रगर्भं च वज्रपञ्जरकाख्यया श्रीवज्रपञ्जरं नाम कवचं परमाद्भुतं रहस्यं सर्वदेवानां साधकानां विशेषतः यं धृत्वा भगवान् देवः प्रसीदति परः पुमान् यस्य धारणमात्रेण ब्रह्मा लोकपितामहः ईश्वरोऽहं शिवो भीमो वासवोऽपि दिवस्पतिः सूर्यस्तेजो निधिर्देवी चन्द्रमस्तारकेश्वरः वायुश्च बलवान् लोके वरुणो यादसां पतिः कुबेरोऽपि धनाध्यक्षो धर्मराजो यमः स्मृतः यं धृत्वा सहसा विष्णुः संहरिष्यति दानवान् जघान रावणादिश्च किं वक्ष्येऽहमतः परं कवचस्यास्य सुभगे कथितोऽयं मुनिः शिवः त्रिष्टुप्छन्दो देवता च लक्ष्मीनारायणो मतः रमाबीजं पराशक्तिस्तारं कीलकमीश्वरी भोगापवर्गसिद्ध्यर्थं विनियोग इति स्मृतः। ॐ अस्य श्रीलक्ष्मीनारायणकवचस्य शिवऋषिः त्रिष्टुप्छन्दः श्रीलक्ष्मीनारायणदेवता श्रीं बीजं ह्रीं शक्तिः ॐ कीलकं भोगापवर्गसिद्ध्यर्थे पाठे विनियोगः। अथ ध्यानम्। पूर्णेन्दुवदनं पीतवसनं कमलासनं लक्ष्म्याश्रितं चतुर्बाहुं लक्ष्मीनारायणं भजे। अथ कवचम्। ॐ वासुदेवोऽवतु मे मस्तकं सशिरोरुहं ह्रीं ललाटं सदा पातु लक्ष्मी विष्णुः समन्ततः हसौः नेत्रेवता लक्ष्मी गोविन्दो जगतां पतिः ह्रीं नासां सर्वदा पातु लक्ष्मी दामोदरः प्रभुः श्रीं मुखं सततं पातु देवो लक्ष्मी त्रिविक्रमः लक्ष्मीकण्ठं सदा पातु देवो लक्ष्मी जनार्दनः नारायणाय बाहू मे पातु लक्ष्मी गदाग्रजः नमः पार्श्वौ सदा पातु लक्ष्मी नन्दैकनन्दनः अं आं इं ऐं पातु वक्षो ॐ लक्ष्मी त्रिपुरेश्वरः ॐ ॐ ह्रीं ह्रीं पातु कुक्षिं हीं लक्ष्मी गरुडध्वजः ह्रीं ह्रीं ऐं ऐं पातु पृष्ठं हंसौः लक्ष्मी नृसिंहकः ॐ औं अं अः पातु नाभिं ह्रीं लक्ष्मी विष्टरस्रवः कं खं गं घं गुदं पातु श्रीं लक्ष्मी कैटभान्तकः चं छं झं झं पातु शिश्नं लक्ष्मी लक्ष्मीश्वरः प्रभुः टं ठं डं ढं कटिं पातु नारायणाय नायकः तं थं दं धं पातु चोरु नमो लक्ष्मी जगत्पतिः पं फं बं भं पातु जानू ॐ ह्रीं लक्ष्मी चतुर्भुजः यं रं लं वं पातु जङ्घे हसौः लक्ष्मी गदाधरः शं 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 हं पातु गुल्फौ ह्रीं श्रीं लक्ष्मी रथाङ्गभृत् लं छ पादौ सदा पातु मूलं लक्ष्मी सहस्रपात् गं ञं णं नं मं मे पातु लक्ष्मी सह सकलं वपुः इन्द्रो मां पूर्वतः पातु वह्निर्वह्नौ सदावतु यमो मां दक्षिणे पातु नैऋत्यां निरृतिश्च मां वरुणः पश्चिमे व्यान्मां वायव्येवतु मां मरुत् उत्तरे धनदः पायादैशान्यामी सरोवतु वज्रशक्तिदण्डखड्गपाशयष्टिध्वजाङ्किताः
शशूलाः सर्वदा पान्तु दिगीसाः परमार्थदाः अनन्तः पात्वधो नित्यमूर्ध्वे ब्रह्मावताच्च मां दश दिक्षु सदा पातु लक्ष्मीनारायणप्रभुः प्रभाते पातु मां विष्णुर्मध्याह्ने वासुदेवकः दामोदरोऽवतात् सत्यं निषादौ नरसिंहकः संकर्षणो अर्धरात्रे व्यात्रभाते व्यात्रिविक्रमः अनिरुद्धः सर्वकालं विश्वक्सेनश्च सर्वतः रणे राजकुले द्यूते विवाते शत्रुसङ्कटे ॐ ह्रीं हसौः ह्रीं श्रीं मूलं लक्ष्मीनारायणोऽवतु ॐ ॐ ॐ रणराजचौररिपुतः पायाच्च मां केशवः ह्रीं ह्रीं हा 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 हसौः हस हसौः वह्नेर्वतान्माधवः ह्रीं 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 जलपर्वताग्निभयतः पायादनन्तो विभुः श्रीं श्रीं शशसाललं प्रतिदिनं लक्ष्मीधवः पातु माम् इतीदं कवचं दिव्यं वज्रपञ्जरकाभिधं लक्ष्मीनारायणस्येष्टं चतुर्वर्गफलप्रदं सर्वसौभाग्यनिलयं सर्वसारस्वतप्रदं लक्ष्मीसंवननं तत्त्वं परमार्थरसायनं मन्त्रगर्भं जगत्सारं रहस्यं त्रिदिवौकसां दशावारं पठेद्रात्रौ रतान्ते वैष्णवोत्तमः स्वप्ने वरप्रदं पश्येल्लक्ष्मीनारायणं सुधीः त्रिसन्ध्यं यः पठेन्नित्यं कवचं मन्मुखोदितं स याति परमं धाम वैष्णवं वैष्णवेश्वरः महाचीनपदस्थोऽपि यः पठेदात्मचिन्तकः आनन्दपरितस्तूर्णं लभेद्मोक्षं स साधकः गन्धाष्टकेन विलिखेद्द्रवौ भूर्जे जपन्मनुं पीतसूत्रेण संवेष्ट्य सौवर्णेनाथ वेष्टयेत् धारयेद्गुटिकां मूर्ध्नि लक्ष्मीनारायणं स्मरन् रणे रिपुन् विजित्यासु कल्याणी गृहमाविशेत् वन्ध्या वा काकवन्ध्या वा मृतवत्सा च याङ्गना सा बध्नीयान् कण्ठदेशे लभेत् पुत्रांश्चिरायुषः गुरुपदे सतो धृत्वा गुरुं ध्यात्वा मनुं जपन् वर्णलक्षपुरश्चर्याफलमाप्नोति साधकः बहुनोक्तेन किं देवी कवचस्यास्य पार्वती विनानेन न सिद्धिः स्यान्मन्त्रस्यास्य महेश्वरी सर्वागमरहस्याढ्यं तत्त्वात् तत्त्वं परात् परम् अभक्ताय न दातव्यं कुचैलाय दुरात्मने दीक्षिताय कुलीनाय स्वशिष्याय महात्मने महाचीनपदस्थाय दातव्यं कवचोत्तमं गुह्यं गोप्यं महादेवी लक्ष्मीनारायणप्रियं वज्रपञ्जरकं वर्म गोपनीयं स्वयोनिवत् वज्रपञ्जरकं वर्म गोपनीयं स्वयोनिवत् श्रीरुद्रयामले तन्त्रे श्रीदेवी रहस्ये लक्ष्मीनारायणकवचं सम्पूर्णम् विष्णुरक्षास्तोत्रम् अथवा केशवाद्यैस्तु रक्षां कुर्यात् प्रयत्नतः केशवः पातु पादौ मे जङ्घे नारायणोऽवतु माधवो मे कटिं पातु गोविन्दो गुह्यमेव च नाभिं विष्णुश्च मे पातु जठरं मधुसूदनः ऊरु त्रिविक्रमः पातु हृदयं पातु मे नरः श्रीधरः पातु कण्ठं च हृषीकेशो मुखं मम पद्मनाभस्तनौ पातु शीर्षं दामोदरोऽवतु एवं विन्यस्य चाङ्गेषु जपकाले तु साधकः निर्भयो जायते भूतवेतालग्रहराक्षसात् पुनर्नशेत् प्रयत्नेन ध्यानं कुर्वन् समाहितः पुरस्तात् केशवः पातु चक्री जाम्बूनदप्रदः पश्चान्नारायणः सङ्खी नीलजीमूतसन्निभः ऊर्ध्वमिन्दीवरश्यामो माधवस्तु गदाधरः गोविन्दो दक्षिणे पार्श्वे धन्वी चन्द्रप्रभो महान् उत्तरे हलदृग्विष्णुः पद्मकिञ्जल्कमसन्निभः आग्नेयामरविन्दाक्षो मुसली मधुसूदनः त्रिविक्रमः खड्गपाणिर्नैऋत्यां ज्वलनप्रभः वायव्यां माधवो वज्री तरुणादित्यसन्निभः ऐशान्यां पुण्डरीकाक्षः श्रीधरः पट्टिसायुधः विद्युत्प्रभो ऋषिकेश ऊर्ध्वे पातु समुद्गरः अधश्च पद्मनाभो मे सहस्रांशुशमप्रभः सर्वायुधः सर्वशक्तिः सर्वाद्यः सर्वतोमुखः इन्द्रगोपप्रभा पायात् पाशहस्तो पराजितः
स बाह्याभ्यन्तरे देहमव्यद्दामोदरो हरिः। एवं सर्वत्र निश्चिद्रं नाम 12 पञ्जरं। प्रविष्टोऽहं न मे किञ्चित् भयमस्ति कदाचन। एवं रक्षां विधायाथ दुर्धर्षो जायते नरः। सर्वेषु नृहरे मन्त्रवर्गेष्वेवं विधिर्मतः। सर्वेषु नृहरेर्मन्त्रवर्गेष्वेवं विधिर्मतः। सनत्कुमार प्रोक्तं विष्णुरक्षा स्तोत्रं सम्पूर्णम्। अम्बरीषकृतं विष्णुस्तोत्रम्। अम्बरीष उवाच प्रसीद लोकनाथेश मम नाथ जनार्दन। कृष्ण विष्णु जगन्नाथ सर्वलोकनमस्कृत। त्वमादिस्त्वमनादिस्त्वमनन्तः पुरुषः प्रभुः। अप्रमेयो विभुर्विष्णुर्गोविन्दः कमलेक्षणः। महेश्वराङ्गजो मध्ये पुष्करः खगमः खगः। कव्यवाहः कपाली त्वं हव्यवाहः प्रभञ्जनः। आदिदेवः क्रियानन्दः परमात्मात्मनि स्थितः। त्वां प्रपन्नोऽस्मि गोविन्द जय देवकीनन्दन। जय देव जगन्नाथ पाहि मां पुष्करेक्षण। नान्या गतिस्त्वदन्या मे त्वमेव शरणं मम। नान्या गतिस्त्वदन्या मे त्वमेव शरणं मम। श्रीलिङ्गमहापुराणे अम्बरीषकृतं विष्णुस्तोत्रं सम्पूर्णम्। श्रीगणेशाय नमः। श्रीभैरव उवाच अधुना देवी वक्ष्यामि लक्ष्मीनारायणस्य ते कवचं मन्त्रगर्भं च वज्रपञ्जरकाख्यया। श्रीवज्रपञ्जरं नाम कवचं परमाद्भुतं। रहस्यं सर्वदेवानां साधकानां विशेषतः। यं धृत्वा भगवान् देवः प्रसीदति परः पुमान्। यस्य धारणमात्रेण ब्रह्मालोकपितामहः। ईश्वरोऽहं शिवो भीमो वासवोऽपि दिवस्पतिः। सूर्यस्तेजो निधिर्देवी चन्द्रमस्तारकेश्वरः। वायुश्च बलवान् लोके वरुणो यादसाम्पतिः। कुबेरोऽपि धनाध्यक्षो धर्मराजो यमः स्मृतः। यं धृत्वा सहसा विष्णुः संहरिष्यति दानवान्। जघान रावणादिश्च किं वक्ष्येऽहमतः परं। कवचस्यास्य सुभगे कथितोऽयं मुनिः शिवः। त्रिष्टुप्छन्दो देवता च लक्ष्मीनारायणो मतः। रमाबीजं पराशक्तिस्तारं कीलकमीश्वरी। भोगापवर्गसिद्ध्यर्थं विनियोग इति स्मृतः। ॐ अस्य श्रीलक्ष्मीनारायणकवचस्य शिवऋषिः त्रिष्टुप्छन्दः। श्रीलक्ष्मीनारायणदेवता। श्रीं बीजं ह्रीं शक्तिः। ॐ कीलकं भोगापवर्गसिद्ध्यर्थे पाठे विनियोगः। अथ ध्यानम्। पूर्णेन्दुवदनं पीतवसनं कमलासनं। लक्ष्म्याश्रितं चतुर्बाहुं लक्ष्मीनारायणं भजे। अथ कवचम्। ॐ वासुदेवोऽवतु मे मस्तकं सशिरोरुहं। ह्रीं ललाटं सदा पातु लक्ष्मी विष्णुः समन्ततः। हसौः नेत्रेवता लक्ष्मी गोविन्दो जगतां पतिः। ह्रीं नासां सर्वदा पातु लक्ष्मी दामोदरः प्रभुः। श्रीं मुखं सततं पातु देवो लक्ष्मी त्रिविक्रमः। लक्ष्मीकण्ठं सदा पातु देवो लक्ष्मी जनार्दनः। नारायणाय बाहू मे पातु लक्ष्मी गदाग्रजः। नमः पार्श्वौ सदा पातु लक्ष्मीनन्दैकनन्दनः। अं आं इं ईं पातु वक्षो ॐ लक्ष्मी त्रिपुरेश्वरः। ॐ ॐ ह्रीं ह्रीं पातु कुक्षिं हीं लक्ष्मी गरुडध्वजः। ह्रीं ह्रीं ऐं ऐं पातु पृष्ठं हंसौः लक्ष्मी नृसिंहकः। ॐ औं अं अः पातु नाभिं ह्रीं लक्ष्मी विष्टरस्रवः। कं खं गं घं गुदं पातु श्रीं लक्ष्मी कैटभान्तकः। चं छं झं झं पातु शिश्नं लक्ष्मी लक्ष्मीश्वरः प्रभुः। टं ठं डं ढं कटिं पातु नारायणाय नायकः। तं थं दं धं पातु चोरु नमो लक्ष्मी जगत्पतिः। पं फं बं भं पातु जानू ॐ ह्रीं लक्ष्मी चतुर्भुजः। यं रं लं वं पातु जङ्घे हसौः लक्ष्मी गदाधरः।
शं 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 हं पातु गुल्फौ ह्रीं श्रीं लक्ष्मीरथाङ्गभृत् लं च पादौ सदा पातु मूलं लक्ष्मीसहस्रपात् गं ञं णं नं मं मे पातु लक्ष्मी सह सकलं वपुः इन्द्रो मां पूर्वतः पातु वह्निर्वह्नौ सदावतु यमो मां दक्षिणे पातु नैऋत्यां निरृतिश्च मां वरुणः पश्चिमे व्यान्मां वायव्येवतु मां मरुत् उत्तरे धनदः पायादैशान्यामी सरोवतु वज्रशक्तिदण्डखड्गपाशयष्टिध्वजाङ्किताः शशूलाः सर्वदा पान्तु दिगीसाः परमार्थदाः अनन्तः पात्वधो नित्यमूर्ध्वे ब्रह्मावताच्च मां दशदिक्षु सदा पातु लक्ष्मीनारायणप्रभुः प्रभाते पातु मां विष्णुर्मध्याह्ने वासुदेवकः दामोदरोऽवतात् सत्यं निषादौ नरसिंहकः संकर्षणो अर्धरात्रे व्यात्रभाते व्यात्रिविक्रमः अनिरुद्धः सर्वकालं विश्वक्सेनश्च सर्वतः रणे राजकुले द्यूते विवाते शत्रुसङ्कटे ॐ ह्रीं हसौः ह्रीं श्रीं मूलं लक्ष्मीनारायणोऽवतु ॐ ॐ ॐ रणराजचौररिपुतः पायाच्च मां केशवः ह्रीं ह्रीं हा हा हसौः हस हसौः वह्नेर्वतान्माधवः ह्रीं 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 जलपर्वताग्निभयतः पायादनन्तो विभुः श्रीं श्रीं शशसाललं प्रतिदिनं लक्ष्मीधवः पातु माम् इतीदं कवचं दिव्यं वज्रपञ्जरकाभिधं लक्ष्मीनारायणश्रेष्ठं चतुर्वर्गफलप्रदं सर्वसौभाग्यनिलयं सर्वसारस्वतप्रदं लक्ष्मीसंवननं तत्त्वं परमार्थरसायनं मन्त्रगर्भं जगत्सारं रहस्यं त्रिदिवौकसां दशावारं पठेद् रात्रौ रतान्ते वैष्णवोत्तमः स्वप्ने वरप्रदं पश्येल्लक्ष्मीनारायणं सुधीः त्रिसन्ध्यं यः पठेन्नित्यं कवचं मन्मुखोदितं स याति परमं धाम वैष्णवं वैष्णवेश्वरः महाचीनपदस्थोऽपि यः पठेदात्मचिन्तकः आनन्दपरितस्तूर्णं लभेद्मोक्षं स साधकः गन्धाष्टकेन विलिखेद्द्रवौ भूर्जे जपन्मनुं पीतसूत्रेण संवेष्ट्य सौवर्णेनाथ वेष्टयेत् धारयेद्गुटिकां मूर्ध्नि लक्ष्मीनारायणं स्मरन् रणे रिपुन् विजित्यासु कल्याणी गृहमाविशेत् वन्ध्या वा काकवन्ध्या वा मृतवत्सा च याङ्गना सा बध्नीयान् कण्ठदेशे लभेत् पुत्रांश्चिरायुषः गुरुपदे सतो धृत्वा गुरुं ध्यात्वा मनुं जपन् वर्णलक्षपुरश्चर्याफलमाप्नोति साधकः बहुनोक्तेन किं देवी कवचस्यास्य पार्वती विनानेन न सिद्धिः स्यान्मन्त्रस्यास्य महेश्वरी सर्वागमरहस्याढ्यं तत्त्वात् तत्त्वं परात् परम् अभक्ताय न दातव्यं कुचैलाय दुरात्मने दीक्षिताय कुलीनाय स्वशिष्याय महात्मने महाचीनपदस्थाय दातव्यं कवचोत्तमं गुह्यं गोप्यं महादेवी लक्ष्मीनारायणप्रियं वज्रपञ्जरकं वर्म गोपनीयं स्वयोनिवत् वज्रपञ्जरकं वर्म गोपनीयं स्वयोनिवत् श्रीरुद्रयामले तन्त्रे श्रीदेवी रहस्ये लक्ष्मीनारायणकवचं सम्पूर्णम् विष्णुरक्षास्तोत्रम् अथवा केशवाद्यैस्तु रक्षां कुर्यात् प्रयत्नतः केशवः पातु पादौ मे जङ्घे नारायणोऽवतु माधवो मे कटिं पातु गोविन्दो गुह्यमेव च नाभिं विष्णुश्च मे पातु जठरं मधुसूदनः ऊरु त्रिविक्रमः पातु हृदयं पातु मे नरः श्रीधरः पातु कण्ठं च हृषीकेशो मुखं मम पद्मनाभस्तनौ पातु शीर्षं दामोदरोऽवतु एवं विन्यस्य चाङ्गेषु जपकाले तु साधकः निर्भयो जायते भूतवेतालग्रहराक्षसात् पुनर्नशेत् प्रयत्नेन ध्यानं कुर्वन् समाहितः पुरस्तात् केशवः पातु चक्री जाम्बूनदप्रदः पश्चान्नारायणः सङ्खी नीलजीमूतसन्निभः ऊर्ध्वमिन्दीवरश्यामो माधवस्तु गदाधरः गोविन्दो दक्षिणे पार्श्वे धन्वी चन्द्रप्रभो महान् उत्तरे हलदृग्विष्णुः पद्मकिञ्जल्कमसन्निभः आग्नेयामरविन्दाक्षो मुसली मधुसूदनः
त्रिविक्रमः खड्गपाणिर्नैऋत्यां ज्वलनप्रभः वायव्यां माधवो वज्री तरुणादित्यसन्निभः ऐशान्यां पुण्डरीकाक्षः श्रीधरः पट्टिसायुधः विद्युत्प्रभो ऋषिकेश ऊर्ध्वे पातु समुद्गरः अधश्च पद्मनाभो मे सहस्रांशुशमप्रभः सर्वायुधः सर्वशक्तिः सर्वाद्यः सर्वतोमुखः इन्द्रगोपप्रभापायात् पाशहस्तो पराजितः सबाह्याभ्यन्तरे देहमव्याद्दामोदरो हरिः एवं सर्वत्र निश्चिद्रं नाम द्वादशपञ्जरम् प्रविष्टोऽहं न मे किञ्चित् भयमस्ति कदाचन एवं रक्षां विधायाथ दुर्धर्षो जायते नरः सर्वेषु नृहरे मन्त्रवर्गेष्वेवं विधिर्मतः सर्वेषु नृहरेर्मन्त्रवर्गेष्वेवं विधिर्मतः सनत्कुमार प्रोक्तं विष्णुरक्षा स्तोत्रं सम्पूर्णम् अम्बरीषकृतं विष्णुस्तोत्रम् अम्बरीष उवाच प्रसीद लोकनाथेश मम नाथ जनार्दन कृष्ण विष्णु जगन्नाथ सर्वलोकनमस्कृत त्वमादिस्त्वमनादिस्त्वमनन्तः पुरुषः प्रभुः अप्रमेयो विभुर्विष्णुर्गोविन्दः कमलेक्षणः महेश्वराङ्गजो मध्ये पुष्करः खगमः खगः कव्यवाहः कपाली त्वं हव्यवाहः प्रभञ्जनः आदिदेवः क्रियानन्दः परमात्मात्मनि स्थितः त्वां प्रपन्नोऽस्मि गोविन्द जय देवकीनन्दन जय देव जगन्नाथ पाहि मां पुष्करेक्षण नान्या गतिस्त्वदन्या मे त्वमेव शरणं मम नान्या गतिस्त्वदन्या मे त्वमेव शरणं मम श्रीलिङ्गमहापुराणे अम्बरीषकृतं विष्णुस्तोत्रं सम्पूर्णम् श्रीगणेशाय नमः। श्रीभैरव उवाच अधुना देवी वक्ष्यामि लक्ष्मीनारायणस्य ते कवचं मन्त्रगर्भं च वज्रपञ्जरकाख्यया श्रीवज्रपञ्जरं नाम कवचं परमाद्भुतं रहस्यं सर्वदेवानां साधकानां विशेषतः यं धृत्वा भगवान् देवः प्रसीदति परः पुमान् यस्य धारणमात्रेण ब्रह्मा लोकपितामहः ईश्वरोऽहं शिवो भीमो वासवोऽपि दिवस्पतिः सूर्यस्तेजो निधिर्देवी चन्द्रमस्तारकेश्वरः वायुश्च बलवान् लोके वरुणो यादसां पतिः कुबेरोऽपि धनाध्यक्षो धर्मराजो यमः स्मृतः यं धृत्वा सहसा विष्णुः संहरिष्यति दानवान् जघान रावणादिश्च किं वक्ष्येऽहमतः परं कवचस्यास्य सुभगे कथितोऽयं मुनिः शिवः त्रिष्टुप्छन्दो देवता च लक्ष्मीनारायणो मतः रमाबीजं पराशक्तिस्तारं कीलकमीश्वरी भोगापवर्गसिद्ध्यर्थं विनियोग इति स्मृतः ॐ अस्य श्रीलक्ष्मीनारायणकवचस्य शिवऋषिः त्रिष्टुप्छन्दः श्रीलक्ष्मीनारायणदेवता श्रीं बीजं ह्रीं शक्तिः ॐ कीलकं भोगापवर्गसिद्ध्यर्थे पाठे विनियोगः अथ ध्यानम् पूर्णेन्दुवदनं पीतवसनं कमलासनं लक्ष्म्याश्रितं चतुर्बाहुं लक्ष्मीनारायणं भजे अथ कवचम् ॐ वासुदेवोऽवतु मे मस्तकं सशिरोरुहं ह्रीं ललाटं सदा पातु लक्ष्मी विष्णुः समन्ततः हसौः नेत्रेवता लक्ष्मी गोविन्दो जगतां पतिः ह्रीं नासां सर्वदा पातु लक्ष्मी दामोदरः प्रभुः श्रीं मुखं सततं पातु देवो लक्ष्मी त्रिविक्रमः लक्ष्मीकण्ठं सदा पातु देवो लक्ष्मी जनार्दनः नारायणाय बाहू मे पातु लक्ष्मी गदाग्रजः नमः पार्श्वौ सदा पातु लक्ष्मी नन्दैकनन्दनः अं आं इं ईं पातु वक्षो ॐ लक्ष्मी त्रिपुरेश्वरः ॐ ॐ ह्रीं ह्रीं पातु कुक्षिं हीं लक्ष्मी गरुडध्वजः ह्रीं ह्रीं ऐं ऐं पातु पृष्ठं हंसौः लक्ष्मी नृसिंहकः
ॐ औं अं अः पातु नाभिं ह्रीं लक्ष्मीविष्टरस्रवः। कं खं गं घं गुदं पातु श्रीं लक्ष्मीकैटभान्तकः। चं छं झं झं पातु शिश्नं लक्ष्मीश्वरः प्रभुः। टं ठं डं ढं कटिं पातु नारायणाय नायकः। तं थं दं धं पातु चोरु नमो लक्ष्मीजगत्पतिः। पं फं बं भं पातु जानू ॐ ह्रीं लक्ष्मीचतुर्भुजः। यं रं लं वं पातु जङ्घे हसौः लक्ष्मीगदाधरः। शं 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 हं पातु गुल्फौ ह्रीं श्रीं लक्ष्मीरथाङ्गभृत्। लं छ पादौ सदा पातु मूलं लक्ष्मीसहस्रपात्। गं ञं णं नं मं मे पातु लक्ष्मीसह सकलं वपुः। इन्द्रो मां पूर्वतः पातु वह्निर्वह्नौ सदावतु। यमो मां दक्षिणे पातु नैऋत्यां निरृतिश्च मां। वरुणः पश्चिमे व्यान्मां वायव्येवतु मां मरुत्। उत्तरे धनदः पायादैशान्यामी सरोवतु। वज्रशक्तिदण्डखड्गपाशयष्टिध्वजाङ्किताः शशूलाः सर्वदा पान्तु दिगीसाः परमार्थदाः। अनन्तः पात्वधो नित्यमूर्ध्वे ब्रह्मावताच्च मां। दशदिक्षु सदा पातु लक्ष्मीनारायणप्रभुः। प्रभाते पातु मां विष्णुर्मध्याह्ने वासुदेवकः। दामोदरोऽवतात् सत्यं निषादौ नरसिंहकः। सङ्कर्षणो अर्धरात्रे व्यात्रभाते व्यात्रिविक्रमः। अनिरुद्धः सर्वकालं विश्वक्सेनश्च सर्वतः। रणे राजकुले द्यूते विवाते शत्रुसङ्कटे। ॐ ह्रीं हसौः ह्रीं श्रीं मूलं लक्ष्मीनारायणोऽवतु। ॐ ॐ ॐ रणराजचौररिपुतः पायाच्च मां केशवः। ह्रीं ह्रीं हा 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 हसौः हस हसौः वह्नेर्वतान्माधवः। ह्रीं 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 जलपर्वताग्निभयतः पायादनन्तो विभुः। श्रीं श्रीं शशसाललं प्रतिदिनं लक्ष्मीधवः पातु माम्। इतीदं कवचं दिव्यं वज्रपञ्जरकाभिधं। लक्ष्मीनारायणश्रेष्ठं चतुर्वर्गफलप्रदं। सर्वसौभाग्यनिलयं सर्वसारस्वतप्रदं। लक्ष्मीसंवननं तत्त्वं परमार्थरसायनं। मन्त्रगर्भं जगत्सारं रहस्यं त्रिदिवौकसां। दशावारं पठेद्रात्रौ रतान्ते वैष्णवोत्तमः। स्वप्ने वरप्रदं पश्येल्लक्ष्मीनारायणं सुधीः। त्रिसन्ध्यं यः पठेन्नित्यं कवचं मन्मुखोदितं। स याति परमं धाम वैष्णवं वैष्णवेश्वरः। महाचीनपदस्थोऽपि यः पठेदात्मचिन्तकः। आनन्दपरितस्तूर्णं लभेद्मोक्षं स साधकः। गन्धाष्टकेन विलिखेद्द्रवौ भूर्जे जपन्मनुं। पीतसूत्रेण संवेष्ट्य सौवर्णेनाथ वेष्टयेत्। धारयेद्गुटिकां मूर्ध्नि लक्ष्मीनारायणं स्मरन्। रणे रिपुन् विजित्यासु कल्याणी गृहमाविशेत्। वन्ध्या वा काकवन्ध्या वा मृतवत्सा च याङ्गना। सा बध्नीयान् कण्ठदेशे लभेत् पुत्रांश्चिरायुषः। गुरुपदे सतो धृत्वा गुरुं ध्यात्वा मनुं जपन्। वर्णलक्षपुरश्चर्यफलमाप्नोति साधकः। बहुनोक्तेन किं देवी कवचस्यास्य पार्वती। विनानेन न सिद्धिः स्यान्मन्त्रस्यास्य महेश्वरी। सर्वागमरहस्याढ्यं तत्त्वात् तत्त्वं परात् परम्। अभक्ताय न दातव्यं कुचैलाय दुरात्मने। दीक्षिताय कुलीनाय स्वशिष्याय महात्मने। महाचीनपदस्थाय दातव्यं कवचोत्तमं। गुह्यं गोप्यं महादेवी लक्ष्मीनारायणप्रियं। वज्रपञ्जरकं वर्म गोपनीयं स्वयोनिवत्। वज्रपञ्जरकं वर्म गोपनीयं स्वयोनिवत्। श्रीरुद्रयामले तन्त्रे श्रीदेवी रहस्ये लक्ष्मीनारायणकवचं सम्पूर्णम्। विष्णुरक्षास्तोत्रम् अथवा केशवाद्यैस्तु रक्षां कुर्यात् प्रयत्नतः। केशवः पातु पादौ मे जङ्घे नारायणोऽवतु। माधवो मे कटिं पातु गोविन्दो गुह्यमेव च। नाभिं विष्णुश्च मे पातु जठरं मधुसूदनः। ऊरु त्रिविक्रमः पातु हृदयं पातु मे नरः। श्रीधरः पातु कण्ठं च हृषीकेशो मुखं मम। पद्मनाभस्तनौ पातु शीर्षं दामोदरोऽवतु। एवं विन्यस्य चाङ्गेषु जपकाले तु साधकः। निर्भयो जायते भूतवेतालग्रहराक्षसात्।
पुनर्नसेत् प्रयत्नेन ध्यानं कुर्वन् समाहितः। पुरस्तात् केशवः पातु चक्री जाम्बूनदप्रदः। पश्चान्नारायणः सङ्खी नीलजीमूतसन्निभः। ऊर्ध्वमिन्दीवरश्यामो माधवस्तु गदाधरः। गोविन्दो दक्षिणे पार्श्वे धन्वी चन्द्रप्रभो महान्। उत्तरे हलदृग्विष्णुः पद्मकिञ्जल्कमसन्निभः। आग्नेयामरविन्दाक्षो मुसली मधुसूदनः। त्रिविक्रमः खड्गपाणिर्नैऋत्यां ज्वलनप्रभः। वायव्यां माधवो वज्री तरुणादित्यसन्निभः। ऐशान्यां पुण्डरीकाक्षः श्रीधरः पट्टिसायुधः। विद्युत्प्रभो ऋषिकेश ऊर्ध्वे पातु समुद्गरः। अधश्च पद्मनाभो मे सहस्रांशुशमप्रभः। सर्वायुधः सर्वशक्तिः सर्वाद्यः सर्वतोमुखः। इन्द्रगोपप्रभापायात् पाशहस्तो पराजितः। सबाह्याभ्यन्तरे देहमव्याद्दामोदरो हरिः। एवं सर्वत्र निश्चिद्रं नाम 12 पञ्जरम्। प्रविष्टोऽहं न मे किञ्चित् भयमस्ति कदाचन। एवं रक्षां विधायाथ दुर्धर्षो जायते नरः। सर्वेषु नृहरे मन्त्रवर्गेष्वेवं विधिर्मतः। सर्वेषु नृहरेर्मन्त्रवर्गेष्वेवं विधिर्मतः। सनत्कुमार प्रोक्तं विष्णुरक्षा स्तोत्रं सम्पूर्णम्। अम्बरीषकृतं विष्णुस्तोत्रम्। अम्बरीष उवाच प्रसीद लोकनाथेश मम नाथ जनार्दन। कृष्ण विष्णु जगन्नाथ सर्वलोकनमस्कृत। त्वमादिस्त्वमनादिस्त्वमनन्तः पुरुषः प्रभुः। अप्रमेयो विभुर्विष्णुर्गोविन्दः कमलेक्षणः। महेश्वराङ्गजो मध्ये पुष्करः खगमः खगः। कव्यवाहः कपाली त्वं हव्यवाहः प्रभञ्जनः। आदिदेवः क्रियानन्दः परमात्मात्मनि स्थितः। त्वां प्रपन्नोऽस्मि गोविन्द जय देवकीनन्दन। जय देव जगन्नाथ पाहि मां पुष्करेक्षण। नान्या गतिस्त्वदन्या मे त्वमेव शरणं मम। नान्या गतिस्त्वदन्या मे त्वमेव शरणं मम। श्रीलिङ्गमहापुराणे अम्बरीषकृतं विष्णुस्तोत्रं सम्पूर्णम्। श्रीगणेशाय नमः। श्रीभैरव उवाच अधुना देवी वक्ष्यामि लक्ष्मीनारायणस्य ते। कवचं मन्त्रगर्भं च वज्रपञ्जरकाख्यया। श्रीवज्रपञ्जरं नाम कवचं परमाद्भुतं। रहस्यं सर्वदेवानां साधकानां विशेषतः। यं धृत्वा भगवान् देवः प्रसीदति परः पुमान्। यस्य धारणमात्रेण ब्रह्मा लोकपितामहः। ईश्वरोऽहं शिवो भीमो वासवोऽपि दिवस्पतिः। सूर्यस्तेजो निधिर्देवी चन्द्रमस्तारकेश्वरः। वायुश्च बलवान् लोके वरुणो यादसाम्पतिः। कुबेरोऽपि धनाध्यक्षो धर्मराजो यमः स्मृतः। यं धृत्वा सहसा विष्णुः संहरिष्यति दानवान्। जघान रावणादिश्च किं वक्ष्येऽहमतः परम्। कवचस्यास्य सुभगे कथितोऽयं मुनिः शिवः। त्रिष्टुप्छन्दो देवता च लक्ष्मीनारायणो मतः। रमाबीजं पराशक्तिस्तारं कीलकमीश्वरी। भोगापवर्गसिद्ध्यर्थं विनियोग इति स्मृतः। ॐ अस्य श्रीलक्ष्मीनारायणकवचस्य शिवऋषिः त्रिष्टुप्छन्दः। श्रीलक्ष्मीनारायणदेवता श्रीं बीजं ह्रीं शक्तिः ॐ कीलकं भोगापवर्गसिद्ध्यर्थे पाठे विनियोगः। अथ ध्यानम्। पूर्णेन्दुवदनं पीतवसनं कमलासनं। लक्ष्म्याश्रितं चतुर्बाहुं लक्ष्मीनारायणं भजे। अथ कवचम्। ॐ वासुदेवोऽवतु मे मस्तकं सशिरोरुहं। ह्रीं ललाटं सदा पातु लक्ष्मी विष्णुः समन्ततः। हसौः नेत्रेवता लक्ष्मी गोविन्दो जगतां पतिः। ह्रीं नासां सर्वदा पातु लक्ष्मी दामोदरः प्रभुः। श्रीं मुखं सततं पातु देवो लक्ष्मी त्रिविक्रमः।
लक्ष्मीकण्ठं सदा पातु देवो लक्ष्मीजनार्दनः। नारायणाय बाहू मे पातु लक्ष्मीगदाग्रजः। नमः पार्श्वौ सदा पातु लक्ष्मीनन्दैकनन्दनः। आम् इं ऐं पातु वक्षो ॐ लक्ष्मीत्रिपुरेश्वरः। ॐ ह्रीं ह्रीं पातु कुक्षिं हीं लक्ष्मीगरुडध्वजः। ह्रीं ह्रीं ऐं पातु पृष्ठं हंसौः लक्ष्मीनृसिंहकः। ॐ अं अः पातु नाभिं ह्रीं लक्ष्मीविष्टरस्रवः। खं गं घं गुदं पातु श्रीं लक्ष्मीकैटभान्तकः। चं छं झं झं पातु शिश्नं लक्ष्मीश्वरः प्रभुः। ठं ठं डं ढं कटिं पातु नारायणाय नायकः। तं थं दं धं पातु चोरु नमो लक्ष्मीजगत्पतिः। पं फं बं भं पातु जानू ॐ ह्रीं लक्ष्मीचतुर्भुजः। यं रं लं वं पातु जङ्घे हसौः लक्ष्मीगदाधरः। शं सं शं हं पातु गुल्फौ ह्रीं श्रीं लक्ष्मीरथाङ्गभृत्। लं छ पादौ सदा पातु मूलं लक्ष्मीसहस्रपात्। गं ञं णं नं मं मे पातु लक्ष्मीसह सकलं वपुः। इन्द्रो मां पूर्वतः पातु वह्निर्वह्नौ सदावतु। यमो मां दक्षिणे पातु नैऋत्यां निरृतिश्च मां। वरुणः पश्चिमे व्यान्मां वायव्येवतु मां मरुत्। उत्तरे धनदः पायादैशान्यामी सरोवतु। वज्रशक्तिदण्डखड्गपाशयष्टिध्वजाङ्किताः शशूलाः सर्वदा पान्तु दिगीसाः परमार्थदाः। अनन्तः पात्वधो नित्यमूर्ध्वे ब्रह्मावताच्च मां। दशदिक्षु सदा पातु लक्ष्मीनारायणप्रभुः। प्रभाते पातु मां विष्णुर्मध्याह्ने वासुदेवकः। दामोदरोऽवतात् सत्यं निषादौ नरसिंहकः। संकर्षणो अर्धरात्रे व्यात्रभाते व्यात्रिविक्रमः। अनिरुद्धः सर्वकालं विश्वक्सेनश्च सर्वतः। रणे राजकुले द्यूते विवाते शत्रुसङ्कटे। ॐ ह्रीं हसौः ह्रीं श्रीं मूलं लक्ष्मीनारायणोऽवतु। ॐ रणराजचौररिपुतः पायाच्च मां केशवः। ह्रीं ह्रीं हा हसौः हसौः वह्नेर्वतान्माधवः। ह्रीं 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 जलपर्वताग्निभयतः पायादनन्तो विभुः। श्रीं श्रीं शशसाललं प्रतिदिनं लक्ष्मीधवः पातु माम्। इतीदं कवचं दिव्यं वज्रपञ्जरकाभिधं। लक्ष्मीनारायणश्रेष्ठं चतुर्वर्गफलप्रदं। सर्वसौभाग्यनिलयं सर्वसारस्वतप्रदं। लक्ष्मीसंवननं तत्त्वं परमार्थरसायनं। मन्त्रगर्भं जगत्सारं रहस्यं त्रिदिवौकसां। दशावारं पठेद् रात्रौ रतान्ते वैष्णवोत्तमः। स्वप्ने वरप्रदं पश्येल्लक्ष्मीनारायणं सुधीः। त्रिसन्ध्यं यः पठेन्नित्यं कवचं मन्मुखोदितं। स याति परमं धाम वैष्णवं वैष्णवेश्वरः। महाचीनपदस्थोऽपि यः पठेदात्मचिन्तकः। आनन्दपरितस्तूर्णं लभेद्मोक्षं स साधकः। गन्धाष्टकेन विलिखेद्द्रवौ भूर्जे जपन्मनुं। पीतसूत्रेण संवेष्ट्य सौवर्णेनाथ वेष्टयेत्। धारयेद्गुटिकां मूर्ध्नि लक्ष्मीनारायणं स्मरन्। रणे रिपुन् विजित्यासु कल्याणी गृहमाविशेत्। वन्ध्या वा काकवन्ध्या वा मृतवत्सा च याङ्गना। सा बध्नीयान् कण्ठदेशे लभेत् पुत्रांश्चिरायुषः। गुरुपदे सतो धृत्वा गुरुं ध्यात्वा मनुं जपन्। वर्णलक्षपुरश्चर्याफलमाप्नोति साधकः। बहुनोक्तेन किं देवी कवचस्यास्य पार्वती। विनानेन न सिद्धिः स्यान्मन्त्रस्यास्य महेश्वरी। सर्वागमरहस्याढ्यं तत्त्वात् तत्त्वं परात्परम्। अभक्ताय न दातव्यं कुचैलाय दुरात्मने। दीक्षिताय कुलीनाय स्वशिष्याय महात्मने। महाचीनपदस्थाय दातव्यं कवचोत्तमं। गुह्यं गोप्यं महादेवी लक्ष्मीनारायणप्रियं। वज्रपञ्जरकं वर्म गोपनीयं स्वयोनिवत्। वज्रपञ्जरकं वर्म गोपनीयं स्वयोनिवत्। श्रीरुद्रयामले तन्त्रे श्रीदेवी रहस्ये लक्ष्मीनारायणकवचं सम्पूर्णम्। विष्णुरक्षास्तोत्रम् अथवा केशवाद्यैस्तु रक्षां कुर्यात् प्रयत्नतः। केशवः पातु पादौ मे जङ्घे नारायणोऽवतु।
माधवो मे कटिं पातु गोविन्दो गुह्यमेव च नाभिं विष्णुश्च मे पातु जठरं मधुसूदनः ऊरु त्रिविक्रमः पातु हृदयं पातु मे नरः श्रीधरः पातु कण्ठं च हृषीकेशो मुखं मम पद्मनाभस्तनौ पातु शीर्षं दामोदरोऽवतु एवं विन्यस्य चाङ्गेषु जपकाले तु साधकः निर्भयो जायते भूतवेतालग्रहराक्षसात् पुनर्नशेत् प्रयत्नेन ध्यानं कुर्वन् समाहितः पुरस्तात् केशवः पातु चक्री जाम्बूनदप्रदः पश्चान्नारायणः सङ्खी नीलजीमूतसन्निभः ऊर्ध्वमिन्दीवरश्यामो माधवस्तु गदाधरः गोविन्दो दक्षिणे पार्श्वे धन्वी चन्द्रप्रभो महान् उत्तरे हलदृग्विष्णुः पद्मकिञ्जल्कमसन्निभः आग्नेयामरविन्दाक्षो मुसली मधुसूदनः त्रिविक्रमः खड्गपाणिर्नैऋत्यां ज्वलनप्रभः वायव्यां माधवो वज्री तरुणादित्यसन्निभः ऐशान्यां पुण्डरीकाक्षः श्रीधरः पट्टिसायुधः विद्युत्प्रभो हृषीकेश ऊर्ध्वे पातु समुद्गरः अधश्च पद्मनाभो मे सहस्रांशुशमप्रभः सर्वायुधः सर्वशक्तिः सर्वाद्यः सर्वतोमुखः इन्द्रगोपप्रभापायात् पाशहस्तोपराजितः सबाह्याभ्यन्तरे देहमव्याद्दामोदरो हरिः एवं सर्वत्र निश्चिद्रं नाम 12 पञ्जरम् प्रविष्टोऽहं न मे किञ्चित् भयमस्ति कदाचन एवं रक्षां विधायाथ दुर्धर्षो जायते नरः सर्वेषु नृहरे मन्त्रवर्गेष्वेवं विधिर्मतः सर्वेषु नृहरेर्मन्त्रवर्गेष्वेवं विधिर्मतः सनत्कुमार प्रोक्तं विष्णुरक्षास्तोत्रं सम्पूर्णम् अम्बरीषकृतं विष्णुस्तोत्रम् अम्बरीष उवाच प्रसीद लोकनाथेश मम नाथ जनार्दन कृष्ण विष्णु जगन्नाथ सर्वलोकनमस्कृत त्वमादिस्त्वमनादिस्त्वमनन्तः पुरुषः प्रभुः अप्रमेयो विभुर्विष्णुर्गोविन्दः कमलेक्षणः महेश्वराङ्गजो मध्ये पुष्करः खगमः खगः कव्यवाहः कपाली त्वं हव्यवाहः प्रभञ्जनः आदिदेवः क्रियानन्दः परमात्मात्मनि स्थितः त्वां प्रपन्नोऽस्मि गोविन्द जय देवकीनन्दन जय देव जगन्नाथ पाहि मां पुष्करेक्षण नान्या गतिस्त्वदन्या मे त्वमेव शरणं मम नान्या गतिस्त्वदन्या मे त्वमेव शरणं मम श्रीलिङ्गमहापुराणे अम्बरीषकृतं विष्णुस्तोत्रं सम्पूर्णम् श्रीगणेशाय नमः। श्रीभैरव उवाच अधुना देवी वक्ष्यामि लक्ष्मीनारायणस्य ते कवचं मन्त्रगर्भं च वज्रपञ्जरकाख्यया श्रीवज्रपञ्जरं नाम कवचं परमाद्भुतं रहस्यं सर्वदेवानां साधकानां विशेषतः यं धृत्वा भगवान् देवः प्रसीदति परः पुमान् यस्य धारणमात्रेण ब्रह्मालोकपितामहः ईश्वरोऽहं शिवो भीमो वासवोऽपि दिवस्पतिः सूर्यस्तेजो निधिर्देवी चन्द्रमस्तारकेश्वरः वायुश्च बलवान् लोके वरुणो यादसाम्पतिः कुबेरोऽपि धनाध्यक्षो धर्मराजो यमः स्मृतः यं धृत्वा सहसा विष्णुः संहरिष्यति दानवान् जघान रावणादिश्च किं वक्ष्येऽहमतः परं कवचस्यास्य सुभगे कथितोऽयं मुनिः शिवः त्रिष्टुप्छन्दो देवता च लक्ष्मीनारायणो मतः रमाबीजं पराशक्तिस्तारं कीलकमीश्वरी भोगापवर्गसिद्ध्यर्थं विनियोग इति स्मृतः। ॐ अस्य श्रीलक्ष्मीनारायणकवचस्य शिवऋषिः त्रिष्टुप्छन्दः श्रीलक्ष्मीनारायणदेवता श्रीं बीजं ह्रीं शक्तिः ॐ कीलकं भोगापवर्गसिद्ध्यर्थे पाठे विनियोगः। अथ ध्यानम्
पूर्णेन्दुवदनं पीतवसनं कमलासनं लक्ष्म्याश्रितं चतुर्बाहुं लक्ष्मीनारायणं भजे। अथ कवचम्। ॐ वासुदेवोऽवतु मे मस्तकं सशिरोरुहं। ह्रीं ललाटं सदा पातु लक्ष्मी विष्णुः समन्ततः। हसौः नेत्रे वता लक्ष्मी गोविन्दो जगतां पतिः। ह्रीं नासां सर्वदा पातु लक्ष्मी दामोदरः प्रभुः। श्रीं मुखं सततं पातु देवो लक्ष्मी त्रिविक्रमः। लक्ष्मीकण्ठं सदा पातु देवो लक्ष्मीजनार्दनः। नारायणाय बाहू मे पातु लक्ष्मी गदाग्रजः। नमः पार्श्वौ सदा पातु लक्ष्मीनन्दैकनन्दनः। अं आं इं ईं पातु वक्षो ॐ लक्ष्मी त्रिपुरेश्वरः। ॐ ॐ ह्रीं ह्रीं पातु कुक्षिं हीं लक्ष्मी गरुडध्वजः। ह्रीं ह्रीं ऐं ऐं पातु पृष्ठं हंसौः लक्ष्मी नृसिंहकः। ॐ औं अं अः पातु नाभिं ह्रीं लक्ष्मी विष्टरस्रवः। कं खं गं घं गुदं पातु श्रीं लक्ष्मी कैटभान्तकः। चं छं झं झं पातु शिश्नं लक्ष्मी लक्ष्मीश्वरः प्रभुः। ठं ठं डं ढं कटिं पातु नारायणाय नायकः। तं थं दं धं पातु चोरु नमो लक्ष्मी जगत्पतिः। पं फं बं भं पातु जानू ॐ ह्रीं लक्ष्मी चतुर्भुजः। यं रं लं वं पातु जङ्घे हसौः लक्ष्मी गदाधरः। शं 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 हं पातु गुल्फौ ह्रीं श्रीं लक्ष्मी रथाङ्गभृत्। लं छ पादौ सदा पातु मूलं लक्ष्मी सहस्रपात्। गं ञं णं नं मं मे पातु लक्ष्मी सह सकलं वपुः। इन्द्रो मां पूर्वतः पातु वह्निर्वह्नौ सदावतु। यमो मां दक्षिणे पातु नैऋत्यां निरृतिश्च मां। वरुणः पश्चिमे व्यान्मां वायव्येवतु मां मरुत्। उत्तरे धनदः पायादैशान्यामी सरोवतु। वज्रशक्तिदण्डखड्गपाशयष्टिध्वजाङ्किताः शशूलाः सर्वदा पान्तु दिगीसाः परमार्थदाः। अनन्तः पात्वधो नित्यमूर्ध्वे ब्रह्मावताच्च मां। दशदिक्षु सदा पातु लक्ष्मीनारायणप्रभुः। प्रभाते पातु मां विष्णुर्मध्याह्ने वासुदेवकः। दामोदरो वतात् सत्यं निषादौ नरसिंहकः। संकर्षणो अर्धरात्रे व्यात्रभाते व्यात्रिविक्रमः। अनिरुद्धः सर्वकालं विश्वक्सेनश्च सर्वतः। रणे राजकुले द्यूते विवाते शत्रुसङ्कटे। ॐ ह्रीं हसौः ह्रीं श्रीं मूलं लक्ष्मीनारायणोऽवतु। ॐ ॐ ॐ रणराजचौररिपुतः पायाच्च मां केशवः। ह्रीं ह्रीं हा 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 हसौः हस हसौः वह्नेर्वतान्माधवः। ह्रीं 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 जलपर्वताग्निभयतः पायादनन्तो विभुः। श्रीं श्रीं शशशाललं प्रतिदिनं लक्ष्मीधवः पातु माम्। इतीदं कवचं दिव्यं वज्रपञ्जरकाभिधं। लक्ष्मीनारायणश्रेष्ठं चतुर्वर्गफलप्रदं। सर्वसौभाग्यनिलयं सर्वसारस्वतप्रदं। लक्ष्मीसंवननं तत्त्वं परमार्थरसायनं। मन्त्रगर्भं जगत्सारं रहस्यं त्रिदिवौकसां। दशावारं पठेद्रात्रौ रतान्ते वैष्णवोत्तमः। स्वप्ने वरप्रदं पश्येल्लक्ष्मीनारायणं सुधीः। त्रिसन्ध्यं यः पठेन्नित्यं कवचं मन्मुखोदितं। स याति परमं धाम वैष्णवं वैष्णवेश्वरः। महाचीनपदस्थोऽपि यः पठेदात्मचिन्तकः। आनन्दपरितस्तूर्णं लभेद्मोक्षं ससाधकः। गन्धाष्टकेन विलिखेद्द्रवौ भूर्जे जपन्मनुं। पीतसूत्रेण संवेष्ट्य सौवर्णेनाथ वेष्टयेत्। धारयेद्गुटिकां मूर्ध्नि लक्ष्मीनारायणं स्मरन्। रणे रिपुन् विजित्यासु कल्याणी गृहमाविशेत्। वन्ध्या वा काकवन्ध्या वा मृतवत्सा च याङ्गना। सा बध्नीयान् कण्ठदेशे लभेत् पुत्रांश्चिरायुषः। गुरुपदे सतो धृत्वा गुरुं ध्यात्वा मनुं जपन्। वर्णलक्षपुरश्चर्याफलमाप्नोति साधकः। बहुनोक्तेन किं देवी कवचस्यास्य पार्वती। विनानेन न सिद्धिः स्यान्मन्त्रस्यास्य महेश्वरी। सर्वागमरहस्याढ्यं तत्त्वात् तत्त्वं परात् परम्। अभक्ताय न दातव्यं कुचैलाय दुरात्मने। दीक्षिताय कुलीनाय स्वशिष्याय महात्मने। महाचीनपदस्थाय दातव्यं कवचोत्तमं।
गुह्यं गोप्यं महादेवी लक्ष्मीनारायणप्रियं वज्रपञ्जरकं वर्म गोपनीयं स्वयोनिवत् वज्रपञ्जरकं वर्म गोपनीयं स्वयोनिवत्। श्रीरुद्रयामले तन्त्रे श्रीदेवी रहस्ये लक्ष्मीनारायणकवचं सम्पूर्णम्। विष्णुरक्षास्तोत्रम् अथवा केशवाद्यैस्तु रक्षां कुर्यात् प्रयत्नतः। केशवः पातु पादौ मे जङ्घे नारायणोऽवतु। माधवो मे कटिं पातु गोविन्दो गुह्यमेव च। नाभिं विष्णुश्च मे पातु जठरं मधुसूदनः। ऊरु त्रिविक्रमः पातु हृदयं पातु मे नरः। श्रीधरः पातु कण्ठं च हृषीकेशो मुखं मम। पद्मनाभस्तनौ पातु शीर्षं दामोदरोऽवतु। एवं विन्यस्य चाङ्गेषु जपकाले तु साधकः निर्भयो जायते भूतवेतालग्रहराक्षसात्। पुनर्नशेत् प्रयत्नेन ध्यानं कुर्वन् समाहितः। पुरस्तात् केशवः पातु चक्री जाम्बूनदप्रदः। पश्चान्नारायणः शङ्खी नीलजीमूतसन्निभः। ऊर्ध्वमिन्दीवरश्यामो माधवस्तु गदाधरः। गोविन्दो दक्षिणे पार्श्वे धन्वी चन्द्रप्रभो महान्। उत्तरे हलदृग्विष्णुः पद्मकिञ्जल्कमसन्निभः। आग्नेयामरविन्दाक्षो मुसली मधुसूदनः। त्रिविक्रमः खड्गपाणिर्नैऋत्यां ज्वलनप्रभः। वायव्यां माधवो वज्री तरुणादित्यसन्निभः। ऐशान्यां पुण्डरीकाक्षः श्रीधरः पट्टिसायुधः। विद्युत्प्रभो हृषीकेश ऊर्ध्वे पातु समुद्गरः। अधश्च पद्मनाभो मे सहस्रांशुशमप्रभः। सर्वायुधः सर्वशक्तिः सर्वाद्यः सर्वतोमुखः। इन्द्रगोपप्रभापायात् पाशहस्तो पराजितः। सबाह्याभ्यन्तरे देहमव्यद्दामोदरो हरिः। एवं सर्वत्र निश्छिद्रं नाम द्वादशपञ्जरम्। प्रविष्टोऽहं न मे किञ्चित् भयमस्ति कदाचन। एवं रक्षां विधायाथ दुर्धर्षो जायते नरः। सर्वेषु नृहरे मन्त्रवर्गेष्वेवं विधिर्मतः। सर्वेषु नृहरेर्मन्त्रवर्गेष्वेवं विधिर्मतः। सनत्कुमार प्रोक्तं विष्णुरक्षास्तोत्रं सम्पूर्णम्। अम्बरीषकृतं विष्णुस्तोत्रम्। अम्बरीष उवाच प्रसीद लोकनाथेश मम नाथ जनार्दन। कृष्ण विष्णो जगन्नाथ सर्वलोकनमस्कृत। त्वमादिस्त्वमनादिस्त्वमनन्तः पुरुषः प्रभुः। अप्रमेयो विभुर्विष्णुर्गोविन्दः कमलेक्षणः। महेश्वराङ्गजो मध्ये पुष्करः खगमः खगः। कव्यवाहः कपाली त्वं हव्यवाहः प्रभञ्जनः। आदिदेवः क्रियानन्दः परमात्मात्मनि स्थितः। त्वां प्रपन्नोऽस्मि गोविन्द जय देवकीनन्दन। जय देव जगन्नाथ पाहि मां पुष्करेक्षण। नान्या गतिस्त्वदन्या मे त्वमेव शरणं मम। नान्या गतिस्त्वदन्या मे त्वमेव शरणं मम। श्रीलिङ्गमहापुराणे अम्बरीषकृतं विष्णुस्तोत्रं सम्पूर्णम्।